श्रीमान् वेंकटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम्। श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम्। श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम्। कामादधिव सञ्जीयात् कश्चिदद्भुतकेसरी। कामादधिव सञ्जीयात् कश्चिदद्भुतकेसरी। कामादधिव सञ्जीयात् कश्चिदद्भुतकेसरी। तपनेन्द्वग्निनयनः तापानपचिनोतु नः। तपनेन्द्वग्निनयनः तापान् अपचिनोतु नः। तपनेन्द्वग्निनयनः तापान् अपचिनोतु नः। तापनीयरहस्यानां सारः कामासिका हरिः। तापनीयरहस्यानां सारः कामासिका हरिः। तापनीयरहस्यानां सारः कामासिका हरिः। आकण्ठमादिपुरुषं कण्ठीरवमुपरि कुण्ठितारातिम्। आकण्ठमादिपुरुषं कण्ठीरवमुपरि कुण्ठितारातिम्। आकण्ठमादिपुरुषं कण्ठीरवमुपरि कुण्ठितारातिम्। वेगोपकण्ठसङ्गात् विमुक्तवैकुण्ठ बहुमतिमुपासे। वेगोपकण्ठसङ्गात् विमुक्तवैकुण्ठ बहुमतिमुपासे। वेगोपकण्ठसङ्गात् विमुक्तवैकुण्ठ बहुमतिमुपासे। बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्क बन्धरमणीयम्। बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्क बन्धरमणीयम्। बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्क बन्धरमणीयम्। विषमविलोचनं ईडे वेगवती पुलिनकेलिनरसिंहम्। विषमविलोचनमीडे वेगवती पुलिनकेलिनरसिंहम्। विषमविलोचनमीडे वेगवती पुलिनकेलिनरसिंहम्। स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटित प्रत्यङ्मुखावस्थितिः। स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटित प्रत्यङ्मुखावस्थितिः। स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटित प्रत्यङ्मुखावस्थितिः। प्रायेण प्रणिपेदुषां प्रभुरसौ योऽहं निजं शिक्षयन् कामानातनुतात् अशेष जगतां कामासिका केसरी। प्रायेण प्रणिपेदुषां प्रभुरसौ योगं निजं शिक्षयन् कामानातनुतात् अशेष जगतां कामासिका केसरी। प्रायेण प्रणिपेदुषां प्रभुरसौ योगं निजं शिक्षयन् कामानातनुतात् अशेष जगतां कामासिका केसरी। विकस्वर नखस्वरुक्षतहिरण्यवक्षस्थली निरर्गल विनिर्गल द्रुधिर सिन्धु सन्ध्यायिताः। विकस्वर नखस्वरुक्षतहिरण्यवक्षस्थली निरर्गल विनिर्गल द्रुधिर सिन्धु सन्ध्यायिताः। विकस्वर नखस्वरुक्षतहिरण्यवक्षस्थली निरर्गल विनिर्गल द्रुधिर सिन्धु सन्ध्यायिताः। अवन्तु मदनासिका मनुज पञ्चवक्त्रस्य माम् अहं प्रथमिका मिथः प्रकटिता हवा बाहवः। अवन्तु मदनासिका मनुज पञ्चवक्त्रस्य माम् अहं प्रथमिका मिथः प्रकटिता हवा बाहवः। अवन्तु मदनासिका मनुज पञ्चवक्त्रस्य माम् अहं प्रथमिका मिथः प्रकटिता हवा बाहवः।
सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृधि परिस्फुटद्भृगुटिकेऽपि वक्त्रे कृते सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृधि परिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृधि परिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटकेसरिन्दनुजडिम्भदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते कृपाकपटकेसरिन्दनुडडिम्भदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते कृपाकपटकेसरिन्दनुजडिम्भदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः इति निश्चितधीश्रयामि नित्यम् हृहरे वेहवती तटाश्रयं त्वाम् इति निश्चितधीश्रयामि नित्यम् नृहरे वेगवती तटाश्रयं त्वाम् इति निश्चितधीश्रयामि नित्यम् नृहरे वेगवती तटाश्रयं त्वाम् इत्थं सुतः सहृदिहाष्टभिरेष पद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः इत्थं स्तुतः सकृदिहाष्टभिरेष पद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः इत्थं स्तुतः सकृदिहाष्टभिरेष पद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः दुर्धान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान् दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान् दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीमते निगमान्तमहादेशिकाय नमः।